ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतम् अथ एकादशोऽध्यायः। सूत उवाच आनर्तान् स उपव्रज्य स्वदृधान् जनपदान् स्वकान् दध्मौदरवरं तेषां विषादं शमयन्निव स उच्चकाशे धबलोदरोदरोऽप्यु उक्रमस्याधरः शोणशोणिमां धात्मायमानकरगञ्जसम्बुडे यथाब्जषण्डे कलहंस उत्स्वनः तमुपश्रुत्य निनदं जग्भयभयावहं प्रत्युद्ययुः सर्वा भर्तृदर्शनालसाः तत्रोपनीतबलयोरवेर्दीपमितावृदाः आत्मा रामं पूर्णकामं निजलाभेन नित्यदा प्रीत्युल्फुल्लमुखाः प्रोचुर्हर्षगद्गदाया गिरा पितरं सर्वसुहृदम् अवितारविभावगाः नतास्मते नादसकाङ्कृपङ्कजं विरिञ्ज वैरिञ्ज सुरेन्द्रवन्दितं परायणं क्षेममिहेच्छदां परं न यत्र कालप्रभवेत् परप्रभुः भवाय नस्त्वं भव विश्वभावन त्वमेव माता सुहृत्पतिः पिता त्वं सद्गुरुर्न परमं च दैवतं यस्यानुवृत्त्या कृतिनो बभूविम अकोसनाथा भवदास्म यद्वयं त्रैविष्टपानामपि दूरदर्शनं प्रेमस्मितस्निग्धनिरीक्षणाननं पश्येम रूपं तव सर्वसौभगम् यर्ह्यम्बुजाक्षापससार भो भवान् कुरून्मधून्वाद सुहृद्दिदृक्षयां तत्राब्दकोटिप्रतिमक्षणो भवे द्रवं विनाक्षरोरिव नस्तवाच्युत इति चोदिरिता वाचः प्रजानां भक्तवत्सलः शृण्वानोऽनुगृहं दृष्ट्या वितन्वन् प्राविशत्पुरीं मधुभोजदशार्हार्ह कुकुरान्दकवृष्णिभिः आत्मतुल्यबलैर्गुप्तां नागैर्भोगवतीमिव सर्वर्तु सर्वविभव पुण्यवृक्ष शलातलाश्रमैः उद्यानोपवनारामैर् पद्माकरश्रियं गोपुरद्वारमार्गेषु कृतकौतुकतोरणां चित्रध्वजपताकाग्रैर् अरन्दप्रतिभादाप्तपां सम्मार्जितमहामार्ग अध्यापनकच्चत्वरां सिक्तां गण्डजलैरुक्तां फलपुष्पाक्षताङ्गुरैः द्वारि द्वारि गृहाणां च दध्यक्षदफलेक्षुभिः अलङ्कृतां पूर्णकुभैः बलिभिर्धूपदीपकैः निशम्य प्रेष्ठमायान्दं वसुदेवो महात्मनाः अक्रूरञ्जोग्रसेनश्च रामश्चाद्भुतविक्रमः प्रद्युम्नश्चारुदेष्णश्च साम्बोजाम्बवदीसुतः प्रकर्षवेगोश्वजशितय शयनासनभोजनाः वारणेन्द्रं पुरस्कृत्य ब्राह्मणैः सुमङ्गलैः शङ्खतुर्यनिनादेन ब्रह्मकोशेन चादृताः प्रत्युज्जग्मुरधैर्हृष्टाः प्रणयागतः साध्वसाः वारमुख्याश्च शतशो यानैस्तदर्शनोत्सुकाः लस्तकुण्डलनिर्बाध कपोलवदनश्रियः नटनर्तकगन्धर्वाः सूदमागतबन्दिनः गायन्ती चोत्तमश्लोक चरितान्यद्भुतानि च भगवास्तत्र बन्धूनां पौराणामनुवर्तिनां यथा विद्युपसङ्गम्य सर्वेषां मानमादधे प्रह्वाभिवादनाशेष करस्पर्शनमिस्तैक्षणैः आश्वास्यच्चाश्वपाकेभ्यो वरैश्चाभिमतैर्विभुः स्वयं च गुरुभिर्विप्रैः दारैस्तविरैरपि
आशीर्भिर्युज्यमानोऽन्यैर्वन्दिभिश्चाविशत्पुरम् राजमार्गं गते कृष्णे द्वारकाया कुलस्त्रियः हर्माण्यारारुरुहुः विप्रास्तदीक्षणमहोत्सवाः नित्यं निरीक्षमाणानां यदपि द्वारकौकसां नैव तृप्यन्ति हीदृशः श्रियो धामाङ्गमुच्युतम् श्रियो निवासो यस्योरः पानपात्रं मुखं दृशां बाहवो लोकपालानां सारङ्गाणां पदाम्बुजं सितातपत्रव्यजन्नैरुपस्कृतः प्रसूनवर्षैरभिवर्षितः पथीं पिशङ्गवासा वनमालया बभौ खनो यथार्कोडुपचापवैद्युतैः प्रविष्टस्तु गृहं पित्रोः परिष्वक्तः स्वमातृभिः ववन्दे शिरसा सप्त देवकी प्रमुखा मुदा ता पुत्रमङ्गमारोप्य स्नेहस्नुदपयोधराः हर्षविह्वलितात्मान शिशिक्षुर्नेत्रजैर्जलैः अधाविशत् स्वभवनं सर्वकाममनुत्तमं प्रसादायत्र पत्नीनां सहस्राणि च षोडश पत्न्यपतिं प्रोष्य गृहानुपागतं विलोक्य सञ्जातमनो महोत्सवाः उत्तस्तुरारात् सकाशनाशनात् कसाकं व्रतैर्विरीडितलोचनानहराः तमात्मजैर्दृष्टिभिरन्दरात्मनां दुरन्दभावा परिरेभिरेपतिं निरुद्धमप्यास्रवदम्बुनेत्रयोर्विलज्जनीतां भृगुवर्यवैक्लवाद् यद्यप्यसौ पार्श्वगतो मृगोगत तदापि तस्यां त्रियुगं नवं नवं पदे पदे काभिरमेद तत्पदा चलापि ये यच्छ्रिर्न जहादि कर्हिचित् एवं नृपाणां क्षितिभारजन्मनाम् औक्षहीणी विपरिवृत्ततेजसां विधाय वैरं श्वसनो यदा नलं मिथो वदेनो परतो निरायुधः स एष नरलोके स्मिन्नन्वतीर्णः स्वमायया रेमे स्त्रीरत्नकूटस्थो भगवान् प्राकृतो यदा उद्दामभवापशिशुलामलगसुहास व्रीडावलोकनिकतो मदनोऽपि यासां सम्मुह्य चापमजहात् प्रमदोतमास्तां यस्येन्द्रियं विमतितुं कुहकैर्न शेकुः तमयं मन्यते लोको ह्यसङ्गमपि सङ्गिनम् आत्मौपम्येन मनुजं व्यापृण्वानं यदो बुधः एतदीशनमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्त ऐर्यदा बुद्धिस्तदाश्रया तं मे निरे बलामूढाः स्त्रैणं चानुव्रतं रखः अप्रमाणविदो भर्तुर्ईश्वरं मतयो यथा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्येन श्रीकृष्णद्वारकाप्रवेशो नाम 11 सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।